सहस्रशीर्षा पुरुषः ॐ सहस्रशीर्षा पुरुषः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सहस्राक्षः सहस्रपात् सहस्राक्षः सहस्रपात् स भूमिं विश्वतो भृत्वा स भूमिं विश्वतो भृत्वा स भूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वम् पुरुष एवेदगुं सर्वम् पुरुष एवेदगुं सर्वम् यद्भूतं यच्च भव्यम् यद्भूतं यश्च भव्यम् यद्भूतं यश्च भव्यम् यच्च भव्यम् यच्च भव्यम् यश्च भव्यम् उतामृतत्वस्येशानः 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 यदन्नेनातिरोहति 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 एतावानस्य महिमा एतावानस्य महिमा एतावानस्य महिमा अथोऽध्यायागश्च पूरुषः अथोऽध्यायागश्च पूरुषः अथोऽध्यायागश्च पूरुषः पादोऽस्य विश्वभूतानि पादोऽस्य विश्वभूतानि पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादस्यामृतं दिवि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वौधैः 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 पुरुषः पादोऽस्येहाबभात् पुनः पादोऽस्येहाबभात् पुनः पादोऽस्येहाबभात् पुनः ततो विश्वं व्यक्रामत् ततो विश्वं व्यक्रामत् ततो विश्वं व्यक्रामत् शासनानशने अभि शासनानशने अभि शासनासने अभि तस्मात् विराट जायत तस्मात् विराट जायत तस्मात् विराट जायत विराजो अधिपुरुषः विराजो अधिपुरुषः विराजो अधिपुरुषः स जातो अत्यरिच्यत स जातो अत्यरिच्यत स जातो अत्यरिच्यत पश्चाद्भूमिमदो पुरः पश्चाद्भूमिमधो पुरः पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा यत्पुरुषेण हविषा यत्पुरुषेण हविषा देवा यज्ञमदन्वद देवा यज्ञमतन्वद देवा यज्ञमतन्वद वसन्तो अस्यासीदाज्यम् वसन्तो अस्यासीदाज्यम् वसन्तो अस्यासीदाज्यम् वसन्तो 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 अस्यासीदाज्यम् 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 ग्रीष्म इद्मः शरदभिः ग्रीष्म इद्मः शरदभिः ग्रीष्म इद्मः शरदभिः सप्तास्यासन् परिदयः सप्तास्यासन् परिदयः सप्तास्यासन् परिदयः त्रिसप्तसमिधकृताः त्रिसप्तसमिधकृताः त्रिसप्तसमिधकृताः
विधः कृताः देवा यज्ञम् तन्वानाः देवा यज्ञम् तन्वानाः देवा यज्ञम् तन्वानाः अवर्धन् पुरुषम् पशुम् अवर्धन् पुरुषम् पशुम् अवर्धन् पुरुषम् पशुम् तम् यज्ञम् बर्हिषि प्रोषन् तम् यज्ञम् बर्हिषि प्रोक्षन् तम् यज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रदः पुरुषम् जातमग्रतः पुरुषम् जातमग्रतः तेन देवा अयजन्त तेन देवा अयजन्त तेन देवा अयजन्त साध्या ऋषयश्च ये साध्या ऋषयश्च ये साध्या ऋषयश्च ये तस्माद् यज्ञाः सर्वहुतः तस्माद् यज्ञात् सर्वहुतः तस्माद् यज्ञात् सर्वहुतः सम्प्रदम् वृषधाज्यम् सम्भृतम् वृषदाज्यम् सम्भृशम् वृषदाज्यम् पशुगस्तागश्चक्रे वायव्यान् पशुगुस्तागश्चक्रे वायव्यान् पशुगुस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये आरण्यान् ग्राम्याश्च ये आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञाः सर्वहुतः तस्माद् यज्ञात् सर्वहुतः तस्माद् यज्ञात् सर्वहुतः रुजः सामानि जज्ञिरे रुषः सामानि जज्ञिरे रुषः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् छन्दागुंसि जज्ञिरे तस्मात् छन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत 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 तस्मादश्व अजायन्त तस्मादश्व अजायन्त तस्मादश्व अजायन्त ये केचो भयादतः ये केचो भयादतः ये केचो भयादतः गावो हजज्ञिरे तस्मात् गावो हजज्ञिरे तस्मात् गावो हजज्ञिरे तस्मात् तस्मात् जात अजावयः तस्मात् जात अजावयः तस्मात् जात अजावयः यत्पुरुषम् व्यददुः यत्पुरुषम् व्यददुः यत्पुरुषम् व्यददुः कदिदा व्यकल्पयन् कदिदा व्यकल्पयन् कदिदा व्यकल्पयन् मुखम् किमस्य कौ बाहु मुखम् किमस्य कौ बाहु मुखम् किमस्य कौ बाहु कावूरूपादा उच्येते कावूरूपादा उच्येते कावूरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् ब्राह्मणोऽस्य मुखमासीत् ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः बाहुराजन्यः कृतः बाहुराजन्यः कृतः ऊरू तदस्य यद्वैश्यः ऊरू तदस्य यद्वैश्यः ऊरू तदस्य यद्वैश्यः तदस्य यद्वैश्यः तदस्य यद्वैश्यः तदस्य यद्वैश्यः पद्भ्यागुम् शूद्रो अजायत पद्भ्यागुम् शूद्रो अजायत पद्भ्यागुम् शूद्रो अजायत चन्द्रमा मनसो जातः
सूर्यो अजायत चक्षो सूर्यो अजायत चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च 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 प्राणाद्वायुरजायत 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 नाभ्या आसीदन्तरिक्षम् नाभ्या आसीदन्तरिक्षम् नाभ्या आसीदन्तरिक्षम् शीर्ष्णौद्यौ समवर्तत श्रीष्णोद्यौ समवर्तत श्रीष्णोद्यौ समवर्तत पद्भ्याम् भूमिर्दिशस्रोत्रात् पद्भ्याम् भूमिर्दिशस्रोत्रात् पद्भ्याम् भूमिर्दिशस्रोत्रात् दिशस्रोत्रात् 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 तथा लोकागुम् अकल्पयन् तथा लोकागुम् अकल्पयन् तथा लोकागुम् अकल्पयन् वेदाहमेदम् पुरुषम् महान्तम् वेदाहमेतम् पुरुषम् महान्तम् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु आदित्यवर्णे तमसस्तु पारे आदित्यवर्णम् तमसस्तु पारे आदित्यवर्णम् तमसस्तु पारे आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः सर्वाणि रूपाणि विचित्य धीरः सर्वाणि रूपाणि विचित्य धीरः विचित्य धीरः विचित्य धीरः विचित्य धीरः नामानि कृत्वाभिवदन यदास्ते नामानि कृत्वा विवदन यदास्ते नामानि कृत्वा विवदन यदास्ते दाता पुरस्ताद्यमुदा जहार दाता पुरस्ताद्वमुजा जहार दाता पुरस्ताद्वमुदा जहार दाता पुरस्ताद् दाता पुरस्ताद्यमुदा जहार द्वमुजा जहार द्वमुजा जहार द्यमुदा जहार द्यमुदा जहार द्यमुदा जहार शक्रप्रभिद्वान् प्रदिशश्चदस्रः शक्रप्रभिद्वान् प्रदिशश्चदस्रः शक्रप्रविद्वान् प्रदिशश्चदस्रः तमेवम् विद्वानमृत इह भवति तमेवम् विद्वानमृत इह भवति तमेवम् विद्वानमृत इह भवति नान्यपन्था अयनाय विद्यते नान्यपन्था अयनाय विद्यते नान्यपन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः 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 तानि धर्माणि प्रथमान्यासन् तानि धर्माणि प्रथमान्यासन् तानि धर्माणि प्रथमान्यासन् ते गणाकम् महिमानः सजन्ते ते हनाकम् महिमानः सञ्चन्ते ते गणाकम् महिमानः सजन्ते यत्र पूर्वे साध्या सन्ति देवाः यत्र पूर्वे साध्या सन्ति देवाः
देवाः सन्ति देवाः सन्ति देवाः ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय अद्भ्यः सम्भूतः अभ्यः सम्भूतः अद्भ्यः सम्भूतः पृथिव्यैरसाः च पृथिव्यैरसाश्च पृथिव्यैरसाश्च विश्वकर्मणः समवर्ततादि विश्वकर्मणः समवर्ततादि विश्वकर्मणः समवर्ततादि तस्य त्वष्टा विदधद्रूपमेधि तस्य त्वष्टा विदधद्रूपमेधि तस्य त्वष्टा विदधद्रूपमेधि तत्पुरुषस्य तत्पुरुषस्य विश्वमाजानमग्रे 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 वेदाहमेतं पुरुषं महान्तम् वेदाहमेतं पुरुषं महान्तम् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् आदित्यवर्णं तमसः परस्तात् आदित्यवर्णं तमसः परस्तात् तमसः परस्तात् तमसः परस्तात् तमसः परस्तात् तमेवं विद्वान् नमृत इह भवति तमेवं विद्वान् नमृत इह भवति तमेवं विद्वान् अमृत इह भवति नान्यपन्दा विद्यते अनाय नान्यपन्दा विद्यते अनाय नान्यः पन्था विद्यते यनाय विद्यते अनाय विद्यते यनाय विद्यते यनाय प्रजापतिश्चरति गर्भे अन्धः प्रजापतिश्चरति गर्भे अन्धः प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते अजायमानो बहुधा विजायते अजायमानो बहुधा विजायते तस्य दीर्घा परिजानन्ति योनिम् तस्य वीरा परिजानन्ति योनिम् तस्य वीरा परिजानन्ति योनिम् मरीचीनां पदमिष्यन्ति भेदसः मरीचीनां पदमिष्यन्ति वेदसः मरीचीनां पदमिष्यन्ति वेदसः यो देवेभ्य आतपति यो देवेभ्यः तपति यो देवेभ्यः तपति यो देवानां पुरोहितः यो देवानां पुरोहितः यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः पूर्वो यो देवेभ्यो जातः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये नमो रुचाय ब्राह्मये नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः रुचं ब्राह्मं जनयन्तः रुचं ब्राह्मं जनयन्तः देव अग्रे तदब्रुवन् देवा अग्रे तदब्रुवन् देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् यस्वैवं ब्राह्मणो विद्यात् यस्त्वैवं ब्राह्मणो विद्यात् ब्राह्मणो विद्यात् ब्राह्मणो विद्यात् ब्राह्मणो विद्यात् तस्य देव असन्वशे
तस्य देवा असन्वशे तस्य देवा असन्वशे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ ह्रीश्च ते लक्ष्मीश्च पत्न्यौ ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे अहोरात्रे पार्श्वे अहोरात्रे पार्श्वे नक्षत्राणि रूपम् नक्षत्राणि रूपम् नक्षत्राणि रूपम् अश्विनौ व्याप्तम् अश्विनौ व्याप्तम् अश्विनौ व्याप्तम् इष्टम् मनिषाण इष्टम् मनिषाण इष्टम् मनिषाण अमुम् मनिषाण अमुम् मनिषाण अमुम् मनिषाण सर्वम् मनिषाण सर्वम् मनिषाण सर्वम् मनिषाण ॐ शान्ति शान्ति शान्तिः